श्रीहरिशरणाष्टकम् ध्येयं वदन्ति शिवमेव हि केचिदन्ये शक्तिं गणेशमपरे तु दिवाकरं वै रूपैस्तुतैरपि विभासि यतस्त्वमेव तस्मात् त्वमेव शरणं मम दीनबन्धो नो सादरो न जनको जननी न जाया नैवात्मजो न च कुलं विपुलं बलं वा सन्दश्यते न किल कोऽपि सहायको मे तस्मात् त्वमेव शरणं मम दीनबन्धो नोपासिता मदमपास्य मया महान्तस्तीर्थानि चास्तिकधिया नहि सेवितानि देवार्चनं च विधिवन्न कृतं कदापि तस्मात् त्वमेव शरणं मम दीनबन्धो दुर्वासना मम सदा परिकर्षयन्ति चित्तं शरीरमपि रोगगणा दहन्ति सञ्जीवनं च करहस्तगतं सदैव तस्मात् त्वमेव शरणं मम दीनबन्धो पूर्वं कृतानि दुरितानि मया तु यानि मृत्वाखिलानि हृदयं परिकम्पते मे ख्याता च ते पतितपावनता तु यस्मात् तस्मात् त्वमेव शरणं मम दीनबन्धो दुःखं जरा जननजं विविधाश्च रोगाः काकश्वसूकरजनिर्निरयच्च पातः त्वद्विस्मृतेः फलमिदं विततं हि लोके तस्मात् त्वमेव शरणं मम दीनबन्धो नीचोऽपि पापवलितोऽपि विनिन्दितोऽपि ब्रूयात्तवाहमिति अस्तु किलैकवारं तं यच्छशीलनिजलोकमिति व्रतं ते तस्मात् त्वमेव शरणं मम दीनबन्धो वेदेषु धर्मवचनेषु तथा गमेषु रामायणेऽपि च पुराणकदम्बके वा सर्वत्र सर्वविधिना गतितस्त्वमेव तस्मात् त्वमेव शरणं मम दीनबन्धो ध्येयं वदन्ति शिवमेव हि केचिदन्ये शक्तिं गणेशमपरे तु दिवाकरं वै रूपैस्तुतैरपि विभासि यतस्त्वमेव तस्मात् त्वमेव शरणं मम दीनबन्धो नो सादरो न जनको जननी न जाया नैवात्मजो न च कुलं विपुलं बलं वा सन्दश्यते न किल कोऽपि सहायको मे तस्मात् त्वमेव शरणं मम दीनबन्धो नोपासिता मदमपास्य मया महान्तस्तीर्थानि चास्तिकधिया नहि सेवितानि
देवार्चनं च विधिवन्न कृतं कदापि तस्मात् त्वमेव शरणं मम दीनबन्धो दुर्वासना मम सदा परिकर्षयन्ति चित्तं शरीरमपि रोगगणा दहन्ति सञ्जीवनं च करहस्तगतं सदैव तस्मात् त्वमेव शरणं मम दीनबन्धो पूर्वं कृतानि दुरितानि मया तु यानि मृत्वाखिलानि हृदयं परिकम्पते मे ख्याता च ते पतितपावनता तु यस्मात् तस्मात् त्वमेव शरणं मम दीनबन्धो दुःखं जराजननजं विविधाश्च रोगाः काकश्वसूकरजनिर्निरयच्च पातः त्वद्विस्मृतेः फलमिदं विततं हि लोके तस्मात् त्वमेव शरणं मम दीनबन्धो नीचोऽपि पापवलितोऽपि विनिन्दितोऽपि ब्रूयात्तवाहमिति अस्तु किलैकवारम् तं यच्छसीलनिजलोकमिते वृतं ते तस्मात् त्वमेव शरणं मम दीनबन्धो वेदेषु धर्मवचनेषु तथा गमेषु रामायणेऽपि च पुराणकदम्बके वा सर्वत्र सर्वविधिना गतितस्त्वमेव तस्मात् त्वमेव शरणं मम दीनबन्धो ध्येयं वदन्ति शिवमेव हि केचिदन्ये शक्तिं गणेशमपरे तु दिवाकरं वै रूपैस्तुतैरपि विभासि यतस्त्वमेव तस्मात् त्वमेव शरणं मम दीनबन्धो नो सादरो न जनको जननी न जाया नैवात्मजो न च कुलं विपुलं बलं वा सन्दस्यते न किल कोऽपि सहायको मे तस्मात् त्वमेव शरणं मम दीनबन्धो नोपासिता मदमपास्य मया महान्तस्तीर्थानि चास्तिकधिया नहि सेवितानि देवार्चनं च विधिवन्न कृतं कदापि तस्मात् त्वमेव शरणं मम दीनबन्धो दुर्वासना मम सदा परिकर्षयन्ति चित्तं शरीरमपि रोगगणा दहन्ति सञ्जीवनं च करहस्तगतं सदैव तस्मात् त्वमेव शरणं मम दीनबन्धो पूर्वं कृतानि दुरितानि मया तु यानि मृत्वाखिलानि हृदयं परिकम्पते मे ख्याता च ते पतितपावनता तु यस्मात् तस्मात् त्वमेव शरणं मम दीनबन्धो दुःखं जराजननजं विविधाश्च रोगाः
काकश्वसूकरजनिर्निरयच्च पातः त्वद्विस्मृतेः फलमिदं विदितं हि लोके तस्मात् त्वमेव शरणं मम दीनबन्धो नीचोऽपि पापवलितोऽपि विनिन्दितोऽपि ब्रूयात्तवाहमिति अस्तु किलैकवारम् तं यच्छसीलनिजलोकमिते व्रतं ते तस्मात् त्वमेव शरणं मम दीनबन्धो वेदेषु धर्मवचनेषु तथा गमेषु रामायणेऽपि च पुराणकदम्बके वा सर्वत्र सर्वविधिना गतितस्त्वमेव तस्मात् त्वमेव शरणं मम दीनबन्धो ध्येयं वदन्ति शिवमेव हि केचिदन्ये शक्तिं गणेशमपरे तु दिवाकरं वै रूपैस्तुतैरपि विभासि यतस्त्वमेव तस्मात् त्वमेव शरणं मम दीनबन्धो नो सादरो न जनको जननी न जाया नैवात्मजो न च कुलं विपुलं बलं वा सन्दस्यते न किल कोऽपि सहायको मे तस्मात् त्वमेव शरणं मम दीनबन्धो नोपासिता मदमपास्य मया महान्तस्तीर्थानि चास्तिकधिया नहि सेवितानि देवार्चनं च विधिवन्न कृतं कदापि तस्मात् त्वमेव शरणं मम दीनबन्धो दुर्वासना मम सदा परिकर्षयन्ति चित्तं शरीरमपि रोगगणा दहन्ति सञ्जीवनं च करहस्तगतं सदैव तस्मात् त्वमेव शरणं मम दीनबन्धो पूर्वं कृतानि दुरितानि मया तु यानि मृत्वाखिलानि हृदयं परिकम्पते मे ख्याता च ते पतितपावनता तु यस्मात् तस्मात् त्वमेव शरणं मम दीनबन्धो दुःखं जरा जननजं विविधाश्च रोगाः काकश्वसूकरजनिर्निरयच्च पातः त्वद्विस्मृतेः फलमिदं विदितं हि लोके तस्मात् त्वमेव शरणं मम दीनबन्धो नीचोऽपि पापवलितोऽपि विनिन्दितोऽपि ब्रूयात्तवाहमिति अस्तु किलैकवारम् तं यच्छसीलनिजलोकमिते व्रतं ते तस्मात् त्वमेव शरणं मम दीनबन्धो वेदेषु धर्मवचनेषु तथा गमेषु रामायणेऽपि च पुराणकदम्बके वा सर्वत्र सर्वविधिना गतितस्त्वमेव तस्मात् त्वमेव शरणं मम दीनबन्धो
ध्येयं वदन्ति शिवमेव हि केचिदन्ये शक्तिं गणेशमपरे तु दिवाकरं वै रूपैस्तुतैरपि विभासि यतस्त्वमेव तस्मात् त्वमेव शरणं मम दीनबन्धो नो सादरो न जनको जननी न जाया नैवात्मजो न च कुलं विपुलं बलं वा सन्दश्यते न किल कोऽपि सहायको मे तस्मात् त्वमेव शरणं मम दीनबन्धो नोपासिता मदमपास्य मया महान्तस्तीर्थानि चास्तिकधिया नहि सेवितानि देवार्चनं च विधिवन्न कृतं कदापि तस्मात् त्वमेव शरणं मम दीनबन्धो दुर्वासना मम सदा परिकर्षयन्ति चित्तं शरीरमपि रोगगणा दहन्ति सञ्जीवनं च करहस्तगतं सदैव तस्मात् त्वमेव शरणं मम दीनबन्धो पूर्वं कृतानि दुरितानि मया तु यानि मृत्वाखिलानि हृदयं परिकम्पते मे ख्याता च ते पतितपावनता तु यस्मात् तस्मात् त्वमेव शरणं मम दीनबन्धो दुःखं जरा जननजं विविधाश्च रोगाः काकश्वसूकरजनिर्निरयच्च पातः त्वद्विस्मृतेः फलमिदं विततं हि लोके तस्मात् त्वमेव शरणं मम दीनबन्धो नीचोऽपि पापवलितोऽपि विनिन्दितोऽपि ब्रूयात्तवाहमिति यस्तु किलैकवारं तं यच्छशीलनिजलोकमिते वृतं ते तस्मात् त्वमेव शरणं मम दीनबन्धो वेदेषु धर्मवचनेषु तथा गमेषु रामायणेऽपि च पुराणकदम्बके वा सर्वत्र सर्वविधिना गतितस्त्वमेव तस्मात् त्वमेव शरणं मम दीनबन्धो ध्येयं वदन्ति शिवमेव हि केचिदन्ये शक्तिं गणेशमपरे तु दिवाकरं वै रूपैस्तुतैरपि विभासि यतस्त्वमेव तस्मात् त्वमेव शरणं मम दीनबन्धो नो सादरो न जनको जननी न जाया नैवात्मजो न च कुलं विपुलं बलं वा सन्दश्यते न किल कोऽपि सहायको मे तस्मात् त्वमेव शरणं मम दीनबन्धो नोपासिता मदमपास्य मया महान्तस्तीर्थानि चास्तिकधिया नहि सेवितानि देवार्चनं च विधिवन्न कृतं कदापि
तस्मात् त्वमेव शरणं मम दीनबन्धो दुर्वासना मम सदा परिकर्षयन्ति चित्तं शरीरमपि रोगगणा दहन्ति सञ्जीवनं च करहस्तगतं सदैव तस्मात् त्वमेव शरणं मम दीनबन्धो पूर्वं कृतानि दुरितानि मया तु यानि मृत्वाखिलानि हृदयं परिकम्पते मे ख्याता च ते पतितपावनता तु यस्मात् तस्मात् त्वमेव शरणं मम दीनबन्धो दुःखं जरा जननजं विविधाश्च रोगाः काकश्वसूकरजनिर्निरयच्च पातः त्वद्विस्मृतेः फलमिदं विततं हि लोके तस्मात् त्वमेव शरणं मम दीनबन्धो नीचोऽपि पापवलितोऽपि विनिन्दितोऽपि ब्रूयात्तवाहमिति अस्तु किलैकवारम् तं यच्छसीलनिजलोकमिते व्रतं ते तस्मात् त्वमेव शरणं मम दीनबन्धो वेदेषु धर्मवचनेषु तथा गमेषु रामायणेऽपि च पुराणकदम्बके वा सर्वत्र सर्वविधिना गतितस्त्वमेव तस्मात् त्वमेव शरणं मम दीनबन्धो ध्येयं वदन्ति शिवमेव हि केचिदन्ये शक्तिं गणेशमपरे तु दिवाकरं वै रूपैस्तुतैरपि विभासि यतस्त्वमेव तस्मात् त्वमेव शरणं मम दीनबन्धो नो सादरो न जनको जननी न जाया नैवात्मजो न च कुलं विपुलं बलं वा सन्दस्यते न किल कोऽपि सहायको मे तस्मात् त्वमेव शरणं मम दीनबन्धो नोपासिता मदमपास्य मया महान्तस्तीर्थानि चास्तिकधिया नहि सेवितानि देवार्चनं च विधिवन्न कृतं कदापि तस्मात् त्वमेव शरणं मम दीनबन्धो दुर्वासना मम सदा परिकर्षयन्ति चित्तं शरीरमपि रोगगणा दहन्ति सञ्जीवनं च करहस्तगतं सदैव तस्मात् त्वमेव शरणं मम दीनबन्धो पूर्वं कृतानि दुरितानि मया तु यानि मृत्वाखिलानि हृदयं परिकम्पते मे ख्याता च ते पतितपावनता तु यस्मात् तस्मात् त्वमेव शरणं मम दीनबन्धो दुःखं जरा जननजं विविधाश्च रोगाः काकश्वसूकरजनिर्निरयच्च पातः
त्वद्विस्मृतेः फलमिदं विदितं हि लोके तस्मात् त्वमेव शरणं मम दीनबन्धो नीचोऽपि पापवलितोऽपि विनिन्दितोऽपि ब्रूयात्तवाहमिति अस्तु किलैकवारम् तं यच्छसीलनिजलोकमिते व्रतं ते तस्मात् त्वमेव शरणं मम दीनबन्धो वेदेषु धर्मवचनेषु तथा गमेषु रामायणेऽपि च पुराणकदम्बके वा सर्वत्र सर्वविधिना गतितस्त्वमेव तस्मात् त्वमेव शरणं मम दीनबन्धो ध्येयं वदन्ति शिवमेव हि केचिदन्ये शक्तिं गणेशमपरे तु दिवाकरं वै रूपैस्तुतैरपि विभासि यतस्त्वमेव तस्मात् त्वमेव शरणं मम दीनबन्धो नो सादरो न जनको जननी न जाया नैवात्मजो न च कुलं विपुलं बलं वा सन्दस्यते न किल कोऽपि सहायको मे तस्मात् त्वमेव शरणं मम दीनबन्धो नोपासिता मदमपास्य मया महान्तस्तीर्थानि चास्ति धिया नहि सेवितानि देवार्चनं च विधिवन्न कृतं कदापि तस्मात् त्वमेव शरणं मम दीनबन्धो दुर्वासना मम सदा परिकर्षयन्ति चित्तं शरीरमपि रोगगणा दहन्ति सञ्जीवनं च करहस्तगतं सदैव तस्मात् त्वमेव शरणं मम दीनबन्धो पूर्वं कृतानि दुरितानि मया तु यानि मृत्वाखिलानि हृदयं परिकम्पते मे ख्याता च ते पतितपावनता तु यस्मात् तस्मात् त्वमेव शरणं मम दीनबन्धो दुःखं जराजननजं विविधाश्च रोगाः काकश्वशूकरजनिर्निरयच्च पातः त्वद्विस्मृतेः फलमिदं विदितं हि लोके तस्मात् त्वमेव शरणं मम दीनबन्धो नीचोऽपि पापवलितोऽपि विनिन्दितोऽपि ब्रूयात्तवाहमिति अस्तु किलैकवारम् तं यच्छसीलनिजलोकमिते व्रतं ते तस्मात् त्वमेव शरणं मम दीनबन्धो वेदेषु धर्मवचनेषु तथा गमेषु रामायणेऽपि च पुराणकदम्बके वा सर्वत्र सर्वविधिना गतितस्त्वमेव तस्मात् त्वमेव शरणं मम दीनबन्धो ध्येयं वदन्ति शिवमेव हि केचिदन्ये
शक्तिं गणेशमपरे तु दिवाकरं वै रूपैस्तुतैरपि विभासि यतस्त्वमेव तस्मात् त्वमेव शरणं मम दीनबन्धो नो सादरो न जनको जननी न जाया नैवात्मजो न च कुलं विपुलं बलं वा सन्दश्यते न किल कोऽपि सहायको मे तस्मात् त्वमेव शरणं मम दीनबन्धो नोपासिता मदमपास्य मया महान्तस्तीर्थानि चास्तिकधिया नहि सेवितानि देवार्चनं च विधिवन्न कृतं कदापि तस्मात् त्वमेव शरणं मम दीनबन्धो दुर्वासना मम सदा परिकर्षयन्ति चित्तं शरीरमपि रोगगणा दहन्ति सञ्जीवनं च करहस्तगतं सदैव तस्मात् त्वमेव शरणं मम दीनबन्धो पूर्वं कृतानि दुरितानि मया तु यानि मृत्वाखिलानि हृदयं परिकम्पते मे ख्याता च ते पतितपावनता तु यस्मात् तस्मात् त्वमेव शरणं मम दीनबन्धो दुःखं जरा जननजं विविधाश्च रोगाः काकश्वसूकरजनिर्निरयच्च पातः त्वद्विस्मृतेः फलमिदं विततं हि लोके तस्मात् त्वमेव शरणं मम दीनबन्धो नीचोऽपि पापवलितोऽपि विनिन्दितोऽपि ब्रूयात्तवाहमिति अस्तु किलैकवारं तं यच्छसीलनिजलोकमिते वृतं ते तस्मात् त्वमेव शरणं मम दीनबन्धो वेदेषु धर्मवचनेषु तथा गमेषु रामायणेऽपि च पुराणकदम्बके वा सर्वत्र सर्वविधिना गतितस्त्वमेव तस्मात् त्वमेव शरणं मम दीनबन्धो ध्येयं वदन्ति शिवमेव हि केचिदन्ये शक्तिं गणेशमपरे तु दिवाकरं वै रूपैस्तुतैरपि विभासि यतस्त्वमेव तस्मात् त्वमेव शरणं मम दीनबन्धो नो सादरो न जनको जननी न जाया नैवात्मजो न च कुलं विपुलं बलं वा सन्दश्यते न किल कोऽपि सहायको मे तस्मात् त्वमेव शरणं मम दीनबन्धो नोपासिता मदमपास्य मया महान्तस्तीर्थानि चास्तिकधिया नहि सेवितानि देवार्चनं च विधिवन्न कृतं कदापि तस्मात् त्वमेव शरणं मम दीनबन्धो
दुर्वासना मम सदा परिकर्षयन्ति चित्तं शरीरमपि रोगगणा दहन्ति सञ्जीवनं च करहस्तगतं सदैव तस्मात् त्वमेव शरणं मम दीनबन्धो पूर्वं कृतानि दुरितानि मया तु यानि मृत्वाखिलानि हृदयं परिकम्पते मे ख्याता च ते पतितपावनता तु यस्मात् तस्मात् त्वमेव शरणं मम दीनबन्धो दुःखं जराजननजं विविधाश्च रोगाः काकश्वसूकरजनिर्निरयच्च पातः त्वद्विस्मृतेः फलमिदं विततं हि लोके तस्मात् त्वमेव शरणं मम दीनबन्धो नीचोऽपि पापवलितोऽपि विनिन्दितोऽपि ब्रूयात्तवाहमिति अस्तु किलैकवारम् तं यच्छसीलनिजलोकमिते व्रतं ते तस्मात् त्वमेव शरणं मम दीनबन्धो वेदेषु धर्मवचनेषु तथा गमेषु रामायणेऽपि च पुराणकदम्बके वा सर्वत्र सर्वविधिना गतितस्त्वमेव तस्मात् त्वमेव शरणं मम दीनबन्धो ध्येयं वदन्ति शिवमेव हि केचिदन्ये शक्तिं गणेशमपरे तु दिवाकरं वै रूपैस्तुतैरपि विभासि यतस्त्वमेव तस्मात् त्वमेव शरणं मम दीनबन्धो नो सादरो न जनको जननी न जाया नैवात्मजो न च कुलं विपुलं बलं वा सन्दस्यते न किल कोऽपि सहायको मे तस्मात् त्वमेव शरणं मम दीनबन्धो नोपासिता मदमपास्य मया महान्तस्तीर्थानि चास्तिकधिया नहि सेवितानि देवार्चनं च विधिवन्न कृतं कदापि तस्मात् त्वमेव शरणं मम दीनबन्धो दुर्वासना मम सदा परिकर्षयन्ति चित्तं शरीरमपि रोगगणा दहन्ति सञ्जीवनं च करहस्तगतं सदैव तस्मात् त्वमेव शरणं मम दीनबन्धो पूर्वं कृतानि दुरितानि मया तु यानि मृत्वाखिलानि हृदयं परिकम्पते मे ख्याता च ते पतितपावनता तु यस्मात् तस्मात् त्वमेव शरणं मम दीनबन्धो दुःखं जराजननजं विविधाश्च रोगाः काकश्वसूकरजनिर्निरयच्च पातः त्वद्विस्मृतेः फलमिदं विततं हि लोके
तस्मात् त्वमेव शरणं मम दीनबन्धो नीचोऽपि पापवलितोऽपि विनिन्दितोऽपि ब्रूयात्तवाहमिति अस्तु किलैकवारम् तं यच्छसीलनिजलोकमिते वृतं ते तस्मात् त्वमेव शरणं मम दीनबन्धो वेदेषु धर्मवचनेषु तथा गमेषु रामायणेऽपि च पुराणकदम्बके वा सर्वत्र सर्वविधिना गतितस्त्वमेव तस्मात् त्वमेव शरणं मम दीनबन्धो ध्येयं वदन्ति शिवमेव हि केचिदन्ये शक्तिं गणेशमपरे तु दिवाकरं वै रूपैस्तुतैरपि विभासि यतस्त्वमेव तस्मात् त्वमेव शरणं मम दीनबन्धो नो सादरो न जनको जननी न जाया नैवात्मजो न च कुलं विपुलं बलं वा सन्दस्यते न किल कोऽपि सहायको मे तस्मात् त्वमेव शरणं मम दीनबन्धो नोपासिता मदमपास्य मया महान्तस्तीर्थानि चास्ति कृधिया नहि सेवितानि देवार्चनं च विधिवन्न कृतं कदापि तस्मात् त्वमेव शरणं मम दीनबन्धो दुर्वासना मम सदा परिकर्षयन्ति चित्तं शरीरमपि रोगगणा दहन्ति सञ्जीवनं च करहस्तगतं सदैव तस्मात् त्वमेव शरणं मम दीनबन्धो पूर्वं कृतानि दुरितानि मया तु यानि मृत्वाखिलानि हृदयं परिकम्पते मे ख्याता च ते पतितपावनता तु यस्मात् तस्मात् त्वमेव शरणं मम दीनबन्धो दुःखं जरा जननजं विविधाश्च रोगाः काकश्वशूकरजनिर्निरयच्च पातः त्वद्विस्मृतेः फलमिदं विततं हि लोके तस्मात् त्वमेव शरणं मम दीनबन्धो नीचोऽपि पापवलितोऽपि विनिन्दितोऽपि ब्रूयात्तवाहमिति अस्तु किलैकवारम् तं यच्छसीलनिजलोकमिते वृतं ते तस्मात् त्वमेव शरणं मम दीनबन्धो वेदेषु धर्मवचनेषु तथा गमेषु रामायणेऽपि च पुराणकदम्बके वा सर्वत्र सर्वविधिना गतितस्त्वमेव तस्मात् त्वमेव शरणं मम दीनबन्धो ध्येयं वदन्ति शिवमेव हि केचिदन्ये शक्तिं गणेशमपरे तु दिवाकरं वै
रूपैस्तुतैरपि विभासि यतस्त्वमेव तस्मात् त्वमेव शरणं मम दीनबन्धो नो सादरो न जनको जननी न जाया नैवात्मजो न च कुलं विपुलं बलं वा सन्दस्यते न किल कोऽपि सहायको मे तस्मात् त्वमेव शरणं मम दीनबन्धो नोपासिता मदमपास्य मया महान्तस्तीर्थानि चास्तिकधिया नहि सेवितानि देवार्चनं च विधिवन्न कृतं कदापि तस्मात् त्वमेव शरणं मम दीनबन्धो दुर्वासना मम सदा परिकर्षयन्ति चित्तं शरीरमपि रोगगणा दहन्ति सञ्जीवनं च करहस्तगतं सदैव तस्मात् त्वमेव शरणं मम दीनबन्धो पूर्वं कृतानि दुरितानि मया तु यानि मृत्वाखिलानि हृदयं परिकम्पते मे ख्याता च ते पतितपावनता तु यस्मात् तस्मात् त्वमेव शरणं मम दीनबन्धो दुःखं जरा जननजं विविधाश्च रोगाः काकश्वसूकरजनिर्निरयच्च पातः त्वद्विस्मृतेः फलमिदं विततं हि लोके तस्मात् त्वमेव शरणं मम दीनबन्धो नीचोऽपि पापवलितोऽपि विनिन्दितोऽपि ब्रूयात्तवाहमिति यस्तु किलैकवारं तं यच्छसीलनिजलोकमिते वृतं ते तस्मात् त्वमेव शरणं मम दीनबन्धो वेदेषु धर्मवचनेषु तथा गमेषु रामायणेऽपि च पुराणकदम्बके वा सर्वत्र सर्वविधिना गतितस्त्वमेव तस्मात् त्वमेव शरणं मम दीनबन्धो ध्येयं वदन्ति शिवमेव हि केचिदन्ये शक्तिं गणेशमपरे तु दिवाकरं वै रूपैस्तुतैरपि विभासि यतस्त्वमेव तस्मात् त्वमेव शरणं मम दीनबन्धो नो सादरो न जनको जननी न जाया नैवात्मजो न च कुलं विपुलं बलं वा सन्दस्यते न किल कोऽपि सहायको मे तस्मात् त्वमेव शरणं मम दीनबन्धो नोपासिता मदमपास्य मया महान्तस्तीर्थानि चास्तिकधिया नहि सेवितानि देवार्चनं च विधिवन्न कृतं कदापि तस्मात् त्वमेव शरणं मम दीनबन्धो दुर्वासना मम सदा परिकर्षयन्ति चित्त
चित्तं शरीरमपि रोगगणा दहन्ति सञ्जीवनं च करहस्तगतं सदैव तस्मात् त्वमेव शरणं मम दीनबन्धो पूर्वं कृतानि दुरितानि मया तु यानि मृत्वाखिलानि हृदयं परिकम्पते मे ख्याता च ते पतितपावनता तु यस्मात् तस्मात् त्वमेव शरणं मम दीनबन्धो दुःखं जरा जननजं विविधाश्च रोगाः काकश्वसूकरजनिर्निरयच्च पातः त्वद्विस्मृतेः फलमिदं विततं हि लोके तस्मात् त्वमेव शरणं मम दीनबन्धो नीचोऽपि पापवलितोऽपि विनिन्दितोऽपि ब्रूयात्तवाहमिति अस्तु किलैकवारम् तं यच्छसीलनिजलोकमिते वृतं ते तस्मात् त्वमेव शरणं मम दीनबन्धो वेदेषु धर्मवचनेषु तथा गमेषु रामायणेऽपि च पुराणकदम्बके वा सर्वत्र सर्वविधिना गतितस्त्वमेव तस्मात् त्वमेव शरणं मम दीनबन्धो ध्येयं वदन्ति शिवमेव हि केचिदन्ये शक्तिं गणेशमपरे तु दिवाकरं वै रूपैस्तुतैरपि विभासि यतस्त्वमेव तस्मात् त्वमेव शरणं मम दीनबन्धो नो सादरो न जनको जननी न जाया नैवात्मजो न च कुलं विपुलं बलं वा सन्दस्यते न किल कोऽपि सहायको मे तस्मात् त्वमेव शरणं मम दीनबन्धो नोपासिता मदमपास्य मया महान्तस्तीर्थानि चास्तिकधिया नहि सेवितानि देवार्चनं च विधिवन्न कृतं कदापि तस्मात् त्वमेव शरणं मम दीनबन्धो दुर्वासना मम सदा परिकर्षयन्ति चित्तं शरीरमपि रोगगणा दहन्ति सञ्जीवनं च करहस्तगतं सदैव तस्मात् त्वमेव शरणं मम दीनबन्धो पूर्वं कृतानि दुरितानि मया तु यानि मृत्वाखिलानि हृदयं परिकम्पते मे ख्याता च ते पतितपावनता तु यस्मात् तस्मात् त्वमेव शरणं मम दीनबन्धो दुःखं जरा जननजं विविधाश्च रोगाः काकश्वसूकरजनिर्निरयच्च पातः त्वद्विस्मृतेः फलमिदं विततं हि लोके तस्मात् त्वमेव शरणं मम दीनबन्धो नीचो
पूज्योऽपि पापवलितोऽपि विनिन्दितोऽपि ब्रूयात्तवाहमिति अस्तु किग्लैकवारम् तं यच्छसीलनिजलोकमिते व्रतं ते तस्मात् त्वमेव शरणं मम दीनबन्धो वेदेषु धर्मवचनेषु तथागमेषु रामायणेऽपि च पुराणकदम्बके वा सर्वत्र सर्वविधिना गतितस्त्वमेव तस्मात् त्वमेव शरणं मम दीनबन्धो।